7 मंत्र सुनते ही आपका शत्रु आपको सताना छोड़ देगा, क्योंकि दैत्यों के खानदान से बिलोंग करने वाले कुछ दुष्टों की प्रजातियां इस धरती पर अभी भी मौजूद हैं, जो नित्य पृथ्वी पर भ्रमण करते हैं और मानव से दानव रूपी शत्रु बनकर किसी भले इंसान को सताकर खुद को सुरमा समझते हैं। आज मैं उन्हीं दैत्य रूपी सूरमाओं को नाश करने वाले दैत्य गुरु शुक्रदेव का 7 ऐसे मंत्रों का उच्चारण पाठ करने जा रहा हूं, जिसके प्रभाव से सभी दुष्ट पापी दैत्य रूपी शत्रुओं से मुक्ति और सभी मनोकामनाओं की पूर्ति शीघ्र होगी। भक्तों, सनातन धर्म शास्त्रों के मुताबिक कुंडली में उपस्थित ग्रहों के कुप्रभावों से व्यक्ति शत्रु बाधा, आर्थिक तंगी और अनेकों प्रकार के बाधाओं से ग्रसित हो जाते हैं। मान्यता है कि अगर व्यक्ति के जीवन में जब बाधाएं उथल पुथल मचाने लगे तो शुक्रदेव का मंत्र जाप करने से या मंत्र उच्चारण पाठ को श्रवण करने से व्यक्ति सभी प्रकार के बाधाओं से मुक्त हो जाते हैं। अगर आपके कार्यों में कोई शत्रु विघ्न बाधा उत्पन्न करता है, आपको बेवजह परेशान करता है और प्राण लेने की इच्छा रखता है, तो आप भी शुक्रदेव के इस मंत्र उच्चारण पाठ में शामिल होकर सभी शत्रुओं से मुक्ति और सभी सुखों से लाभान्वित होने का वरदान शुक्रदेव से प्राप्त कर सकते हैं। एक बात पर विशेष ध्यान दें कि आप चिंताओं से मुक्त होकर सही कर्म करते रहें और जब भी मौका मिले मंत्र उच्चारण पाठ को सुनते समय सभी शत्रुओं से मुक्ति और सभी मनोकामनाओं को पूर्ण करने की विनती शुक्रदेव से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार सुने। सभी मनोरथ पूर्ण होगी और शत्रु आपको भूल कर भी नहीं सता पाएगा। भक्तों, ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदे नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ सुं शुक्राय नमः। ॐ दैत्यगुरवे नमः। ॐ बलपराक्रमाय नमः। ॐ सुरशत्रुसुहृदय नमः। ॐ कलेशनाशकराय नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको यह वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे।